हृदस्पन्दनम् मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनं प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दन हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां दिव्यतेजं कविराजं योगीजन आत्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकं विघ्ननाशं दीर्घश्वास नमामि हे गर्वमारकं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं ततश्च भल्लालेश्वरम् अस्ति वरदाविनायकं पञ्चमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजं विघ्नेश्वरं महागणपतिं नमामि अष्टदेवम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां धरूणि लभते वरं च प्रीत्यार्थी लभते प्रेमं विद्यार्थी लभते विद्यां च मोक्ष्यार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां पार्वतेयं महाकायं रुद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिवनन्दम् अपूर्वमङ्गलस्पर्शनं लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां प्रेममूर्ति कामपूर्तिं चराचर हृदस्पन्दनं मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनं प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां दिव्यतेजं कविराजं योगीजन आत्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकं विघ्ननाशं दीर्घश्वास नमामि हे गर्वमारकं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं ततश्च भल्लालेश्वरम् अस्ति वरदाविनायकं पञ्चमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजं विघ्नेश्वरं महागणपतिं नमामि अष्टदेवम् हे गजानन
लभते वरं च प्रीत्यार्थी लभते प्रेमम् विद्यार्थी लभते विद्यां च मोक्षार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् पार्वतेयं महाकायं वृद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिवरण्डं पूर्वमङ्गलस्पर्शनं लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् प्रेममूर्ति कामपूर्तिं चराचरहृदस्पन्दनं मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनं प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् दिव्यतेजं कविराजं योगीजन आत्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकं विघ्ननाशं दीर्घश्वास नमामि हे गर्वमारकम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं ततश्च भल्लालेश्वरम् अस्ति वरदाविनायकम् पञ्चमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजं विघ्नेश्वरं महागणपतिं नमामि अष्टदेवम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् धरूणि लभते वरं च प्रीत्यार्थी लभते प्रेमम् विद्यार्थी लभते विद्यां च मोक्षार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् पार्वतेयं महाकायं रुद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्
शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकम् विघ्ननाशं दीर्घश्वास नमामि हे गर्वमारकम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकम् ततश्च भल्लालेश्वरम् अस्ति वरदाविनायकम् पञ्चमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजं विघ्नेश्वरं महागणपतिं नमामि अष्टदेवम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। धरूणि लभते वरं च प्रीत्यार्थी लभते प्रेमम् विद्यार्थी लभते विद्यां च मोक्षार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। पार्वतेयं महाकायं बुद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिवरण्डं पूर्वमङ्गलस्पर्शनं लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। प्रेममूर्ति कामपूर्तिं चराचरहृदस्पन्दनं मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनं प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। दिव्यतेजं कविराजं योगीजन आत्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकम् विघ्ननाशं दीर्घश्वास नमामि हे गर्वमारकम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकम् ततश्च भल्लालेश्वरम् अस्ति वरदाविनायकम् पञ्चमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजं विघ्नेश्वरं महागणपतिं नमामि अष्टदेवम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। धरूणि लभते वरं च प्रीत्यार्थी लभते प्रेमम् विद्यार्थी लभते विद्यां च मोक्षार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामम् हे गजानन गिरिजानन्दन
पार्वतेयं महाकायं रुद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिवनन्दं अपूर्वमङ्गलस्पर्शनं लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् प्रेममूर्ति कामपूर्तिं चराचर हृदस्पन्दनं मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनं प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् दिव्यतेजं कविराजं योगीजन आत्मकारकं शिवानन्दं पराद्वन्दं भावप्रदप्रेमधारकं विघ्ननाशं दीर्घश्वास नमामि हे गर्वमारकं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं ततश्च भल्लालेश्वरम् अस्थिवरदाविनायकं पञ्चमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजं विघ्नेश्वरं महागणपतिं नमामि अष्टदेवम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् धरूणि लभते वरं च प्रीत्यार्थी लभते प्रेमं विद्यार्थी लभते विद्यां च मोक्षार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् पार्वतेयं महाकायं रुद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिवरण्डं अपूर्वमङ्गलस्पर्शनं लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् प्रेममूर्ति कामपूर्तिं चराचर हृदस्पन्दनं
शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकम् विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकम् ततश्च भल्लालेश्वरम् अस्ति वरदाविनायकम् पञ्चमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजम् विघ्नेश्वरं महागणपतिं नमामि अष्टदेवम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् धरूणि लभते वरं च प्रीत्यार्थी लभते प्रेमम् विद्यार्थी लभते विद्यां च मोक्ष्यार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् पार्वतेयं महाकायं रुद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिवनन्दम् अपूर्वमङ्गलस्पर्शनम् लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् प्रेममूर्ति कामपूर्तिं चराचर हृदस्पन्दनम् मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनम् प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् दिव्यतेजं कविराजं योगीजन आत्मकारकम् शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकम् विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकम् ततश्च भल्लालेश्वरम् अस्ति वरदाविनायकम् पञ्चमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजम् विघ्नेश्वरं महागणपतिं नमामि अष्टदेवम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् धरूणि लभते वरं च प्रीत्यार्थी लभते प्रेमम् विद्यार्थी लभते विद्यां च मोक्ष्यार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामम् हे गजानन गिरिजानन्दन
देव रक्ष माम्। एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिवरण्डं पूर्वमङ्गलस्पर्शनं लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणम्। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। प्रेममूर्ति कामपूर्तिं चराचर हृदस्पन्दनं मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनं प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनम्। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। दिव्यतेजं कविराजं योगीजन आत्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकं विघ्ननाशं दीर्घश्वास नमामि हे गर्वमारकम्। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं ततश्च भल्लालेश्वरम् अस्ति वरदाविनायकम्। पञ्चमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजं विघ्नेश्वरं महागणपतिं नमामि अष्टदेवम्। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। धरूणि लभते वरं च प्रीत्यार्थी लभते प्रेमम् विद्यार्थी लभते विद्यां च मोक्ष्यार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामम्। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। पार्वतेयं महाकायं रुद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकम्। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिवनन्दं पूर्वमङ्गलस्पर्शनं लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणम्। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। प्रेममूर्ति कामपूर्तिं चराचर हृदस्पन्दनं मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनं प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनम्। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। दिव्यतेजं कविराजं योगीजन आत्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकं विघ्ननाशं दीर्घश्वास नमामि हे गर्वमारकम्। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष
सिद्धिविनायकम् ततश्च भल्लालेश्वरम् अस्ति वरदाविनायकम् पञ्चमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजम् विघ्नेश्वरं महागणपतिं नमामि अष्टदेवम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् धरूणि लभते वरं च प्रीत्यार्थी लभते प्रेमम् विद्यार्थी लभते विद्यां च मोक्षार्थी लभते धामम् अर्थार्थी लभते